श्रीमहालिङ्गाष्टकम्। महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं। ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम्। काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम्। बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम्। प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं। क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते। यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेततो। दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम्। महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं। महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं। ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम्। काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम्। बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम्। प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं। क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते। यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेततो। दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम्। महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं। महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहम्। ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम्। काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम्। बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम्। प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं। क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव
महालिङ्गं प्रतोष्यते यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्तः शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणात् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम् महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहम् ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम् काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम् बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम् प्रदक्षिणादश्वमेधं नमनात् त्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतोष्यते यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्तः शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणात् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम् महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहम् ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम् काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम् बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम् प्रदक्षिणादश्वमेधं नमनात् त्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतोष्यते यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्तः शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणात् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम् महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहम् ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम् काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम्
बृहत्कुचाम्बा सहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम् प्रदक्षिणादश्वमेधं नमना त्वाञ्जपेयकम् स्तोत्राश्रेराजसूयाख्यं स्मरणात् मुक्तिदायकम् क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम् महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहम् ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम् काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम् बृहत्कुचाम्बा सहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम् प्रदक्षिणादश्वमेधं नमना त्वाञ्जपेयकम् स्तोत्राश्रेराजसूयाख्यं स्मरणात् मुक्तिदायकम् क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम् महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहम् ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम् काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम् बृहत्कुचाम्बा सहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम् प्रदक्षिणादश्वमेधं नमना त्वाञ्जपेयकम् स्तोत्राश्रेराजसूयाख्यं स्मरणात् मुक्तिदायकम् क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम् महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं
महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं
रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्तः शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम् महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहम् ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम् काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम् बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम् प्रदक्षिणादश्वमेधं नमनात् त्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्तः शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम् महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहम् ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम् काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम् बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम् प्रदक्षिणादश्वमेधं नमनात् त्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्तः शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम् महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहम् ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम् काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम् बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं
गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं
गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता
शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात् त्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात् त्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च
महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमना त्वाञ्जपेयकं स्तोत्राश्रेराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमना त्वाञ्जपेयकं स्तोत्राश्रेराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमना त्वाञ्जपेयकं स्तोत्राश्रेराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं
ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात्मुक्तिदायकं क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतोष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात्मुक्तिदायकं क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतोष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात्मुक्तिदायकं क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतोष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेततो
दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणात् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात् त्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणात् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात् त्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणात् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं
प्रदक्षिणादश्वमेधं नमना त्वाञ्जपेयकम् स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमना त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमना त्वाञ्जपेयकम् स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमना त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमना त्वाञ्जपेयकम् स्तोत्राश्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासं च निर्मुक्ता तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्ता शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमना त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं
सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम् काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम् बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम् प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात्मुक्तिदायकं क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्तः शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम् महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहम् ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम् काशीक्षेत्रसमानं च कैलासादधिकं प्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम् बृहत्कुचाम्बासहितं मोकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम् प्रदक्षिणादश्वमेधं नमनात्वाञ्जपेयकं स्तोत्राश्रीराजसूयाख्यं स्मरणात्मुक्तिदायकं क्षेत्रवासं च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यते यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्तः शतायुः सुखमेततो दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम् महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभं श्रीमहालिङ्गाष्टकं शिवार्पणमस्तु।